नमस्कारः। अहं डॉक्टर राकेश कुमार जैन ध्वन्यालोकस्य अस्यां कक्षायां भवतां हार्दम् अभिनन्दनं स्वागतं करोमि। ध्वन्यालोकस्य चतुर्थोद्योतस्य प्रश्नोत्तराणि वयं पश्यामः। तत्र अद्यतनविषयः अस्ति रामायणे महाभारते च अंगीरसः कः इति। तत्र प्रथमः प्रश्नः अस्ति रसाः कति भवन्ति केचते। उत्तरं रसाः नव भवन्ति, तेषां नामानि सन्ति शृङ्गाररसः, हास्यरसः, करुणरसः, रौद्ररसः, वीररसः, भयानकरसः, बीभत्सरसः, अद्भुतरसः, शान्तरसश्च। यथोक्तं शृङ्गारहास्य करुण रौद्रवीरभयानकाः बीभत्साद्भुतसंज्ञौ चेत्यष्टौ नाट्ये रसस्मृताः निर्वेदस्थायि भावोऽस्ति शान्तोऽपि नवमो रसः इति। अग्रे प्रश्नः अस्ति कति स्थायी भावाः सन्ति केचते। स्थायी भावाः नव सन्ति, तेषां नामानि रतिः, हासः, शोकः, क्रोधः, उत्साहः, भयं, जुगुप्सा, विस्मयः, शमश्च। शमस्य एव अपरं नाम निर्वेदः। यथोक्तं रतिर्हासश्च शोकश्च क्रोधोत्साहो भयं तथा जुगुप्सा विस्मयश्चेत्यष्टौ प्रोक्ताः शमोऽपि च। अग्रे प्रश्नः अस्ति रामायणस्य संक्षिप्तपरिचयं ददातु। यथा अस्माकं विषयः अस्ति अद्यतन कक्षायाः यत् रामायणे अंगीरसः कः, तर्हि पूर्वं रामायणस्यापि परिचयः अस्माकं कृते स्यात्। एतदर्थं किञ्चित् अत्र संक्षिप्तपरिचयम् अत्र ददामि। रामायणस्य लेखकः महाकवि वाल्मीकिः अस्ति। यथा वयं जानीमः रामायणम् आदिकाव्यम् अस्ति, अतः तस्य लेखकः महाकवि वाल्मीकिः अपि आदिकविः। काव्यविधा महाकाव्यमस्ति, एतत् आदिकाव्यमित्यपि उच्यते। काण्डानि 7 काण्डानि सन्ति अत्र। बालकाण्डम्, अयोध्याकाण्डम्, अरण्यकाण्डं, किष्किन्धाकाण्डं, सुन्दरकाण्डं, युद्धकाण्डम्, उत्तरकाण्डं च। पद्यानि 24,000 पद्यानि सन्ति। 24,000 पद्य यहाँ पर हैं, इसलिए इसका दूसरा नाम अपरम नाम 24,000 ऐसा भी है। नायकः नायिका प्रतिनायकः कः रामायणे। नायकः श्रीरामचन्द्रः, नायिका सीता, पुनश्च प्रतिनायकः रावणः। रसयोजना अत्र किं वर्तते, तर्हि तस्मिन् विषये उच्यते अंगीरसः करुणरसः अस्ति, अन्येपि रसाः अत्र विद्यन्ते। इदानीं महत्वपूर्णः प्रश्नः अत्र अस्ति रामायणे अंगीरसः कः, सप्रमाणं स्पष्टयतु इति। रामायणस्य अंगीरसः करुणरसः अस्ति। यद्यपि अस्य महाकाव्यस्य नायकः श्रीरामचन्द्रः युद्धद्वारा दुष्टरावणादिराक्षसनिग्रहपूर्वकं विजयं प्राप्नोति, तेन अत्र वीररसस्य प्राधान्यं प्रतीयते, किन्तु निरन्तरं सीतारामयोः शोकभावस्यैव प्राबल्यात् करुणरसस्यैव प्राधान्यं सिद्ध्यते। एतदर्थं कानिचित् प्रमाणानि अत्र प्रस्तूयन्ते। सर्वप्रथमं रामायणमिदं करुणरसप्रधानम् इति मतस्य समर्थने क्रौञ्चवधघटनायाः वर्णनम् अनेकत्र लभ्यते। रामायण में करुणरस की प्रधानता है। इस मत को पुष्ट करने के लिए जो रामायण लिखने से पूर्व महर्षि वाल्मीकि के साथ जो घटना हुई है, उस घटना का उल्लेख प्रायः सभी कवियों ने किया है, जिससे ये सिद्ध करते हैं कि महाकाव्य रामायण में करुणरस की ही प्रधानता है।
सर्वप्रथमं मा निषादप्रतिष्ठां त्वमगमः शाश्वती समाः यत्क्रौञ्चमिथुनादेकमवधीः काममोहितम् इति पद्येन स्वयम् आदिकविः क्रौञ्चवधस्य घटनाम् उल्लिख्य स्वस्य शोकस्य श्लोकरूपेण परिणतिं स्वीकृतवान् अस्ति। अतः अस्य रामायणस्य उत्पत्तिरपि शोकादेव अभूत् इति। द्वितीयं प्रमाणमस्ति महाकवि कालिदासः रघुवंशे वाल्मीकिवर्णनप्रसङ्गे इमां घटनां स्मरति। निषादविद्धाण्डजदर्शनोत्थः श्लोकत्वमापद्यत यस्य शोकः इत्यनेन प्रतीयते यत् क्रौञ्चद्वन्द्ववियोगोत्थः शोकः एव रामायणलेखकस्य वाल्मीकेः परिचायकः। तेन शोकान्वितस्य वाल्मीकेः रचनापि करुणरसयुक्ता इति सिद्ध्यते। काव्यमीमांसायां कविराजशेखरोऽपि घटनामिमां स्मृतवान् अस्ति। अनुप्रेषितश्च सः तथा निषादनिहतसहचरीकं क्रौञ्चयुवानं करुणक्रेङ्कारया गिरा क्रन्दन्तम् उद्वीक्ष्य शोकवान् श्लोकम् उज्जगाद इति। चम्पूरामायणस्य कर्ता भोजराजोऽपि अस्याः घटनायाः उल्लेखं करोति। कञ्चन क्रौञ्चमिथुनात् एकं पञ्चशरविद्धमपि व्याधेनानुविद्धम् इत्यादि। एवमेव आचार्य आनन्दवर्धनोऽपि स्वकीय ध्वन्यालोके किं प्रमाणम् अत्र प्रस्तौति। आनन्दवर्धनाचार्यः रामायणस्य करुणरसप्रधानत्वे अनेकशः चर्चां कृतवान् अस्ति। सर्वप्रथमं प्रथमे उद्योते एव सङ्केतितवान् काव्यस्य आत्मा स एवार्थस्तथा चादिकवे पुरा क्रौञ्चद्वन्द्ववियोगोत्थः शोकः श्लोकत्वमागतः। उपर्युक्तपद्यस्य एव वृत्तौ अपि वृत्तिकारः कथयति विविधवाच्यवाचनकररचना प्रपञ्चचारुणः काव्यस्य स एवार्थः सारभूतः। तथा च आदिकवेः वाल्मीकेः निहतसहचरविरहकातरक्रौञ्चाक्रन्दनजनितः शोकः श्लोकतया परिणतः इति। एवम् एतानि प्रमाणानि सिद्ध्यन्ते यदत्र रामायणे करुणरसः अस्ति। इतोपि प्रमाणम् अस्ति रामायणस्य नायकनायिकयोः सीतारामयोः वनगमनप्रसङ्गात् प्रारभ्य दशरथस्य मरणं, सीताहरणं, पुनः सीतापरित्यागः, पुनः सीतायाः पातालप्रवेशः इत्यादिकाः सर्वाः घटना सामाजिकानां शोकस्थायीभावस्य अभिव्यञ्जकाः सन्ति, येन सहृदयाः करुणरसस्य आस्वादनं कुर्वन्ति। विश्वनाथस्य उक्तिरियं तथा रामायणादीनां भविता दुःखहेतुताः इत्येतत् कथनेन सिद्धं भवति यत् रामायणं करुणरसप्रधानम् आदिकाव्यं विद्यते। अपरः प्रश्नः अस्ति दुःखस्य कारणेभ्यः शोकमरणरोदनादिभ्यः विभावव्यभिचारिभावेभ्यः कथं सुखं भवितुमर्हति, अथवा करुणरसेन दुःखमेव भवति न सुखं। सतर्कमिदं तथ्यं खण्डनीयम्। उत्तरं साहित्यदर्पणकारः अस्मिन् विषये युक्तिद्वयं प्रस्तौति। तत्र प्रथमा युक्तिस्तावत् करुणादावपि रसे जायेत यत्परं सुखं सचेतनाम् अनुभवः प्रमाणं तत्र केवलम्। यदि करुणा बीभत्स भयानकादिरसेषु दुःखं स्यात् तदा एतत् प्रधानेषु काव्येषु कश्चित् सहृदयः एतत्
एतत् प्रधानेषु काव्येषु कश्चित् सरदयः उन्मुखः न स्यात्। एतान् रसान् प्रति अपि सरदयाः उन्मुखाः आकर्षिताश्च दृश्यन्ते। अतः ईदृशाः अपि रसाः आनन्दमयाः एव भवन्ति इति सिद्धं भवति। अपरां युक्तिं प्रस्तौति विश्वनाथः, तथा रामायणादीनां भविता दुःखहेतुताः इति। अर्थात यदि करुणरसः दुःखस्य कारणं भवेत्, तेन च कोऽपि जनः रामायणं पठितुं, श्रोतुं, विचारयितुं वा उन्मुखः न स्यात्, यतः कोऽपि जनः स्वयं दुःखाय न प्रवर्तते। एवं अत्र युक्तिद्वयं प्रस्तुतवान् साहित्यदर्पणकारः। तेन प्रतीयते यत् करुणरसः कदापि दुःखस्य कारणं नास्ति। अधुना महाभारतविषये, महाभारतस्य अङ्गिरसः कः तस्मिन् विषये किञ्चित् अत्र पठामः। तत्र आदौ महाभारतस्य प्रश्नः अस्ति महाभारतस्य संक्षिप्तपरिचयं ददातु इति। लेखकः महाकवि कृष्णद्वैपायनव्यासः। काव्यविधा महाकाव्यमस्ति। पर्वाणि 18 पर्वाणि नामानि सन्ति। आदिपर्व, सभापर्व, वनपर्व, विराटपर्व, उद्योगपर्व, भीष्मपर्व, द्रोणपर्व, कर्णपर्व, शल्यपर्व, सौप्तिकपर्व, स्त्रीपर्व, शान्तिपर्व, अनुशासनपर्व, अश्वमेधपर्व, आश्रमवासीपर्व, मौसलपर्व, महाप्रस्थानकपर्व, स्वर्गारोहणपर्व च। पद्यानि 1,00,000 परिमितानि पद्यानि सन्ति। महाभारत में कुल 1,00,000 पद्य हैं, इसलिए इसका दूसरा नाम शतसाहस्री संहिता ये भी देखा जाता है। नायकः, महाभारत के नायक श्री कृष्ण है। महत्वं किं महाभारतस्य, इस विषय में कहा जाता है हमारे भारतीय संस्कृति में 5 रत्न हैं। गीता, विष्णु सहस्रनाम, अनुगीता, भीष्मस्तवराज, गजेंद्र मोक्षाख्यानि पंचरत्नानि महाभारतस्य अंशानि। ये पांचों के पांचों रत्न जो हैं वो महाभारत के ही अंश हैं। संस्कृत महाकाव्य की परंपरा में 3 बृहत्त्रयी काव्य कहे जाते हैं। नेषधीय चरितम, किरातार्जुनीयम, शिशुपालवधम, नेषधीय चरितम। इन बृहत्त्रयी काव्यों की जो कथा वस्तु है वो भी महाभारत से ली गई है। बृहत्त्रयी काव्यानि महाभारतस्य अंशभूतानि। रसयोजना, अंगिरसः, शान्तरसः, मोक्ष पुरुषार्थश्च, अन्येपि रसाः अत्र विद्यन्ते। महाकाव्य की दृष्टि से देखा जाए तो महाभारत में अंगिरस शांतरस है, लेकिन यदि महाभारत को शास्त्र की दृष्टि से देखा जाए तो इसमें मोक्ष पुरुषार्थ की प्रधानता है। शांतरस के अतिरिक्त और रसों की भी प्रधानता इसमें, और रस भी यहाँ पर अंगी के रूप में विद्यमान है। महाभारतस्य विकासः, महाभारत लिखने बैठे महर्षि कृष्णद्वैपायन ने सीधी महाभारत नहीं लिखी। यहाँ 3 भागों में पहले उसका विकास जय, जिसमें 8,800 श्लोक, उसके बाद भारतम जिसमें 24,000 श्लोक, उसके बाद महाभारतम जिसमें 1,00,000 श्लोक प्राप्त होते हैं। इसलिए महाभारत का विकास 3 सोपानों में हुआ। महाभारते अंगिरसः कः सप्रमाणम निरूपयत। महाभारत में अंगिरस कौन सा है, इसको भी सब प्रमाण यहाँ पर अपन निरूपित करते हैं। महाभारते अंगिरसः शांतरसो विद्यते। यद्यपि कौरव पांडवानां युद्धस्य आधिक्यं दृष्ट्वा पाठकानां सामान्यतया वीररसस्य एव भ्रमो भवति, कि यहाँ तो इतना युद्ध को वर्णन है तो क्यों न यहाँ पर वीर रस ही होगा। केचित् पांडवानां निरंतर दुख दर्शनात् अत्र करुणरसस्यापि प्राबल्यम् अंगीकुर्वन्ति, किन्तु पार्यांतिक दृष्ट्या महाभारतमिदं शांतरस प्रधानमेव
विरचितमस्ति। विषयेऽस्मिन् प्रमाणस्वरूपाः केचन बिन्दवः अत्र द्रष्टव्याः। महाभारत में शांतरस ही प्रमुख है। इस बात को सिद्ध करने के लिए यहाँ पर कुछ बिंदु आपके सामने प्रस्तुत कर रहा हूँ। महाभारते यादवानां परस्परं युद्धं कृत्वा विनाशः अभवत्। महाभारत में यादव आपस में युद्ध करके सब नष्ट हो गए, समाप्त हो गए। पांडवानामपि महापथक्लेशेन अनुचिता विपत्तिः आगता। जहाँ तक पांडवों की भी देखें तो उनके भी महामार्ग, महापथ के उनके भी अपने जीवन में बहुत सारे विपत्तियाँ और क्लेश उनके जीवन में देखे जाते हैं। कृष्णस्य व्याध द्वारा विनाशः, अंत में श्री कृष्ण की किसी व्याध के द्वारा मृत्यु इत्यादि सर्वस्यापि विरसम एव अवसानम। इस प्रकार से चाहे यादवों की देख लें, चाहे कौरव पांडवों की देख लें, चाहे भगवान श्री कृष्ण की देख लें, सबकी अवसान जो है वो वीरस के साथ ही हुआ है। एतेन व्यास मुनि ही मुख्यतया मोक्ष पुरुषार्थम शांतरसम च वर्णितवान। इसलिए महाकवि व्यास ने भी मुख्य रूप से इसमें प्रधानता मोक्ष पुरुषार्थ की है और रसों में शांतरस की प्रधानता है, ऐसा स्वीकार किया। सरदयानाम आमोदाय शांतरसः मुमुक्षूणां संतोषाय मोक्ष पुरुषार्थः प्राधान्येन प्रकाशितः। द्वितीयः अत्र बिन्दुः महाभारतस्य अन्य व्याख्या विधायिभिः नीलकंठादिभिरपि पूर्वं लिखितमस्ति यत् महाभारते शांतरसस्य प्राधान्यम अस्ति। महाभारत के और भी व्याख्याकार हुए हैं नीलकंठादि, उन्होंने भी पहले इस बारे में लिखा है कि महाभारत में शांतरस की प्रधानता है। महर्षि व्यासेनापि महाभारते प्रोक्तम, और किसकी बात करें, महर्षि व्यास स्वयं ने भी महाभारत में लिखा है, यथा यथा विपर्येति लोकतंत्रमसारवत् तथा तथा विरागोत्र जायते नात्र संशयः। अर्थात येन क्रमेण संसारस्य निस्सारता अनुभूयते तेनैव क्रमेण वैराग्य भावो वर्धते अत्र नास्ति कोऽपि संदेहः। जैसे जैसे महाभारत हम देखते हैं वैसे वैसे संसार की निस्सारता समझ में आती है, और जैसे जैसे निस्सारता समझ में आती है वैसे वैसे ही मन में वैराग्य भाव बढ़ता है, इसमें कोई संदेह नहीं। किसी शिष्य की यहाँ जिज्ञासा हो सकती है, महाभारते प्रधानतया वीर श्रृंगारादीनां अन्येषामपि रसानां दिग्दर्शनं भवति, तर्हि तद्विरुद्धस्य शांतरस्य अत्र कथं निर्वाहः? समाधानं, यथा आत्मलक्षणस्य प्रधानस्य हस्तपादादिभिः अंगैः विरोधो न भवति, अपितु अंगैः अंगिनः आत्मतत्त्वस्य संपोषणमेव भवति। तथैव प्रधानत्वेन शोभमानाः शृंगारादय रसाः अपि पारमार्थिकरूपेण अन्तः स्थितस्य शांतरसस्य परिपोषणमेव कुर्वन्ति न तु विरोधम्। द्वितीया जिज्ञासा वर्तते, महर्षि व्यासेन महाभारतस्य प्रारंभे तद्वर्ण्य विषयाणाम् अनुक्रमणि लिखिता अस्ति, किन्तु तत्र कुत्रापि शांतरसस्य उल्लेखः न कृतः, कथं? समाधानं, महाभारतस्य अनुक्रमणिकायाम् अपि शांतरसस्य प्राधान्यस्य विवेचनं कृतमस्ति, किन्तु तद्विवेचनं व्यङ्ग्यरूपेण कृतं, न तु वाचकत्वेन अथवा शब्दतः कृतं। यथा पद्यमेकं द्रष्टव्यम्, भगवान् वासुदेवश्च कीर्त्यतेऽत्र सनातनः स हि सत्यामृतं चैव पवित्रं पुण्यमेव च। कहा जाता है महाभारत में भगवान वासुदेवत्र कीर्त्यतेऽत्र सनातनः, सनातन भगवान वासुदेव की यहाँ पर कीर्ति गाई गई है। क्यों? क्योंकि स ही सत्य, अमृत, पवित्रम और पुण्य है। अनेन अयमर्थो व्यङ्ग्यत्वेन विवक्षितो यदत्र महाभारते पांडवादिचरितं यत् कीर्त्यते तत्सर्वम् अवसान विरसम्
अविद्या प्रपंचरूपं च परमार्थस्वरूपस्तु भगवान् वासुदेव अत्र कीर्त्यते तस्यैव शरणागताः जीवाः सुखिनो भवन्ति। महाभारते पूर्वं यादवानां कौरवपाण्डवानां च चरितं वर्णितमस्ति। तदनन्तरं तेषाम् अवसानं प्रदर्श्य सनातनपुरुषस्य वासुदेवस्य उज्ज्वलचरितं हरिवंशवर्णनद्वारा कृतमस्ति। अनेनापि व्यञ्जितं भवति यत् सर्वः मायाप्रपञ्चः विनाशशीलः अस्ति। तस्मिन् यः आसक्तो भवति तस्य अवसानं कौरवपाण्डवादिवत् अवश्यं भवति। अतः सनातनसुखाधारः भगवान वासुदेव एव विद्यते। इस प्रकार इन बिंदुओं से ये स्पष्ट हो जाता है कि यहाँ पर भगवान वासुदेव की ही महत्ता है और भगवान वासुदेव जहाँ पर है वहाँ पर शांत रस की ही प्रधानता सिद्ध होती है। अंतिम प्रश्न: कविषु प्रतिभा गुणस्य सद्भावे को विशेष लाभः? कवियों में यदि प्रतिभा गुण है, प्रतिभा गुण के होने से क्या विशेष लाभ है? यदि कविषु प्रतिभा गुणः स्यात् तर्हि सध्वनि काव्यस्य गुणीभूत व्यंग्य काव्यस्य समाश्रयात् अपरिमित काव्यार्थान् रचयितुं शक्नोति। तस्य कृते कदापि काव्यार्थस्य विरामो नास्ति। यथोक्तम् आनन्दवर्धनाचार्येण ध्वनेरित्थं गुणीभूत व्यंग्यस्य च समाश्रयात् न काव्यार्थ विरामोऽस्ति यदि स्यात् प्रतिभा गुणः। अस्तु, अद्य एतावदेव। पुनः अग्रे नूतनैः प्रश्नैः मिलामः। तावत्पर्यन्तम् अद्येव नमस्कारः, धन्यवादः।